व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये तृतीयः पादः। सुमति भगिनी। आम् श्रूयते। कोलाहलः श्रुतः तस्मात् अनुवदति वा? अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये तृतीयपादः। अथ विभाषावरस्य सङ्ख्याया विधार्थेधा अधिकरणविचाले च एकाद्धोऽध्यमुन्यन्यतरस्याम् द्वित्रियोश्च धमुञ् एधाच्च याप्ये पाशप् पूरणाद् भागेति यादन् प्रागेकादशभ्योच्छन्दसि षष्ठाष्टमाभ्याम्यच मानपश्वङ्गयोः कन्लुकौ च एकादाकिनिच्चा सहाये भूतपूर्वे चरट् षष्ट्यारूप्य च अतिशायने तमभिष्ठनौ तिङश्च द्विवचनविभज्योपपदेतरबीयसुनौ अजादिगुणवचनादेव तुच्छन्दसि प्रशस्यस्य श्रः ज्य च वृद्धस्य च अन्तिकबाढयोर्नेदसाधौ युवाल्पयोः कनन्यतरस्याम् विन्मतोर्लुक् प्रशंसायां रूपप् ईषदसमाप्तौ कल्पब्देश्यदेशीयरः विभाषासुपो बहुपुरस्तात्तु प्रकारवचने जातीयर् प्रागिवात्कः अव्ययसर्वनाम्नामकच् प्राक्टेः
अव्यय सर्वनाम्ना कच् प्राक्तेः अव्यय सर्वनाम्ना अकच् प्राक्तेः अव्यय सर्वनाम्नाम् अकच् प्राक्तेः अव्यय सर्वनाम्नाम् अकच् प्राक्तेः अव्यय सर्वनाम्नाम् अकच् प्राक्तेः अव्यय सर्वनाम्नाम् अकच् प्राक्तेः संयोज्य उच्चारण अव्यय सर्वनाम्नाम् अकच् प्राक्तेः अव्यय सर्वनाम्नाम् अकच् प्राक्तेः कस्यचदः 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 अज्ञाते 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 कुत्सिते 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 संज्ञायाङ्कन् संज्ञायां कन् संज्ञायां कन् अनुकम्पायाम् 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 नीतौ च तद्युक्तात् नीतौ च तद्युक्तात् नीतौ च तद्युक्तात् बह्वचो मनुष्यनां नष्टज्वा बह्वचो मनुष्यनां नष्टज्वा बह्वचो मनुष्यनां नष्टज्वा घनिलचौ च घनिलचौ च घनिलचौ च प्राचामुपादेरडज्वुचौ च प्राचामुपादेरडज्वुचौ च प्राचामुपादेरडज्वुचौ च धन्यवादः भगिनी। धन्यवादः। रूपसुधा भगिनी। नमस्ते भगिनी। हा कं पादं वदति? द्वितीयपादः तृतीयोऽध्यायस्य द्वितीयपादः। हा आरम्भं करोतु। अथ द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः द्वितीयः पादः कर्मण्यन् स्वावामश्च आतोऽनुपसर्गे सुपिस्थः तुन्दशोकयोः परिमृजापणदोः प्रेदाग्यः समीक्षः गापोष्टक् हरतेरनुद्यमनेच् वयसि च आङ्गाचीये अर्हः स्तम्भकर्णयोरमिजपोः क्षमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सत्तेः पूर्वे कर्तरि क्रियो हेतुदाचिल्यानुलोम्येषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादिबहुनान्ति किं लिपि लिपि बलि भक्ति कर्तृचित्रक्षेत्र सख्या जङ्घा भासहर्यत् तद्धनुररुषु कर्म धृतौ न शब्दश्लोककलह गाथा वै चाटसूत्रमन्त्रपदेषु संवशकृतोरिन् हरते धृतिनाथयोः पशौ खले ग्रहिरात्मम्भरिश्च छन्दसि वनसनरक्षिमथां ये जेष्ठश् नासिकास्थनयोध्मादेटोः नाडीमुष्ट्यौ च उदिकूले रुजिवहोः घाब्रे लिहः परिमाणे पचः वितनके च निर्धरुषोस्तुतः असूर्यललाटयोदितपोः उग्रं पश्येरं मदपानिन्धमाश्च प्रियवशे वदः कच् दिशत्परयोस्तापेः वाचि यमो व्रते सर्वयोद्धारिसहोः सर्वकूलाभ्रकरीशेषु खगः मेघत्तिभयेषु प्रियः क्षेमप्रियमग्निश्च आशिते भुवः करणभावयोः ज्ञायां वृजुधारिसपितमगमश्च अन्ताद्यन्ताद्दूरपार सर्वान्तेषुडः आशिषिहरः अपे क्लेशतमसोः कुमारशीर्षयो मैडम संज्ञायां भृतृ सूत्रं पुनः वदतु। संज्ञायां वृजिदारि सहितपि दमः गमश्च अन्ताद्यन्ताद्दूरपार सर्वानन्तेषुडः आशिषिहनः अन्ताद्यन्ताद्दूरपार सर्वानन्तेषुडः आशिषिहनः अपे क्लेशतमसोः कुमारशीर्षोर्निनिः रक्षणे जायापत्योष्टक् अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघ्रविपिनि आढ्यसुभगस्थूलफलित
नाथ प्रियेषु श्व्यत्येष्वच्वौ प्रियः करलेक्युन् कत्तरि भुवः किष्णुष्पुकञौ स्पृशो नुदके क्विप् ऋत्विग्धधृक्ष्णग्निगुष्णिगञ्चु युजि कृञ्चाञ्च स्पृशो नुदके क्विप् क्विन् क्विप् नास्ति क्विन् स्पृशो नुदके क्विन् ऋत्विग्धधृक्ष्णग्निगुष्णिगञ्चु युजि कृञ्चाञ्च त्यदादिषु दृशोनालोचे कञ्च तस्सु दिशदृगयुज विद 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 जिनीराजामुपसर्गेऽपि क्विप् भजोहि छन्दसि मैडम सत्सु द्विष सत्सु दिशदृगयुज विद भिदच्छिद जिनीराजामुपसर्गेऽपि क्विप् सत्सु भजोन्विहि तस्सु दिशदृगयुज विद भिदच्छिद जिनीराजामुपसर्गेऽपि क्विप् भजोन्विहि छन्दसि सकः कश्च कव्यपुरीश पुरीशेषु न्युट् तेनन्तः पादं जनसनखनक्रमगमो विट् अदो नण्डे कव्ये च दुहखौघश्च मन्त्रे श्वेतवहोक्तशस्पुरोडाशोन्विन् अवे यजग विजुपे छन्दसि आतो मणिपश्च अन्येभ्योऽपि दृश्यन्ते पश्च च सुप्यजातौ निनिस्ताचील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने कश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु बहुलं छन्दसि सुकर्मापमन्त्रपुण्येषु प्रियः सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणि निर्विक्रियः दृशेः पनिप् राजनियुधि प्रियः सखे च सप्तम्यां जनेडः पंचम्यां जातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येभ्योऽपि दृश्यते अन्येष्वपि दृश्यते निष्ठा वा जीर्यत् सुयजोर्वनिप् जीर्यते रतृन् छन्दसि लिटः कानज्वा पशुश्च भाषायां सदवशश्रुवः उपेयि वाननाश्वाननूच्छान् च लुङ् अनद्यतने लङ् अभिज्ञावचने भृत् नयदि विभाषा साकाङ्क्षे खशश्वतो लङ् च प्रश्ने चासन्नकाले लट्स्मे अपरो परोक्षे लिट् मैडम मध्ये परोक्षे लिट् परोक्षे विभाषा साकाङ्क्षे परोक्षे लिट् खशश्वतो लञ्च प्रश्ने चासन्नकाले लट्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वो विभाषा पुरी मैडम नन्वोर्विभाषा नन्वोर्विभाषा पुरिलुं चास्मे वर्तमाने लट् लटशत्रुशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षणहेतोक्त्यायाः तौ सत् पुंयजोषाणन् काचील्यवयो वचनशानश् यिङ्धार्यो शत्रकृच्छ्रेणी दिशो मित्रे सुयो यज्ञसंयोगे अर्हः प्रशम्यायाम् आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु कृन् अलङ्कृन् निराकृन् प्रजनोत्पतोन्मत रुच्यपत्रप वृतु सहचर वृतु सहचरिष्णु नेश्छन्दसि भुवश्च ग्लाधिस्थश्चक्ष्णुः त्रशिगृधिक्षिपेत्मुः समितेष्टाभ्योऽघिनुन् सम्पृचाङ्ग्यमाङ्ग्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिदक परिमुख दुषद्विषदृगदुग क्रीड विविचत् यजरज भजाति चरापचरामुभ्याहनश्च वौकशलशखत्रम्बः अपेचलशक
प्रेरक श्रुध्रु मतवतवसक निंद हिंस क्लिशखाद विनाश परिक्षिप परिरट परिवाहि ध्याभाषासूयो मुनि देवीशोश्चोपसर्गे चरण शब्दाताद कर्म कायुच अनुदाते तश्च हलादेः द्विचक्रम्य दन्त्रम्य श्रुद्धि जलसुचलश पतपदः क्रुधो क्रुधमण्डातेभ्यश्च नयः सूददीपदीक्षश्च लशपतपद स्थाभूहन कमगम श्रीभ्य उखै लशपतपद स्थाभूवृषहन कमगम श्रीभ्युकै जल्प भिक्ष पुट्टलुण्ट वृगः शाकन् प्रजोरिणिः दिदृक्षि विश्रीन्व माव्यथाभ्यम परिभूप्रसूभ्यश्च स्पृहि गृहि पतिदयि निद्रा तन्द्रा श्रद्धाभ्य आच धादे शिशदशदोरुः सृघस् यदः मरच भंज भासमिदे भरच विधि विधि चिदेह परच इन्नष्टि सत्तिभ्यः परप गद्गरश्च मैडम सृघस्यदः मरच् अग्रे वदतु। सृघस्यदः मरच भंज भासमिदो घुरच विधि विधि चिदेह घुरच इन्नश्चि सत्तिभ्यः परप गत्वरश्च जागरूकः यजजपदशां गत्वरश्च जागरूकः यजजपदशां यङः नमिकम्प्य स्म्यजस कामहिंस दीपो रग सनासंश भिक्षुः क्या छन्दसि विन्दुरिच्युः क्या छन्दसि आगृगमहन जन किकिनौ लिटि च स्वपितृशोर्नजिङ् श्रुवन्द्योरारुः भियः कृक्लुकनौ शेषभासपिसकसो वरच यश्च यङः भ्राजभास दुर्विद्युतोर्जिप्रुजुग्रावस्तुवः पिप् अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंभ्योड्वसंज्ञायां धः कर्मणिष्ठन् दाम्नि शशयुजस्तुतुदसिचि च मिह पत दशनः करणे खलसु करयो पुवः अर्तिलूधूसु खनसहचर अर्तिलूसु खनसहचर भुवसंज्ञायां कत्तरि चषि देवतयोः नीतकः मतिबुद्धि पूजा तेभ्यश्च कर्मणि दिवापु सर्वसत्सु बहुलमन्येष्वपि नन्वोषमिति भञ्जभास धस्कन्यष्टौ कर्मणि दिवापु सर्वसत्सु बहुलमन्येष्वपि नन्वोषमिति भञ्जभास धस्कर्मण्यष्टौ इति पाणिनीय सूत्रपाठे तृतीयोऽध्यायस्य द्वितीयः पादः। धन्यवादः भगिनी। थैंक यू। सम्यक् उक्तम्। इतोपि अभ्यासं करोतु, इतोपि सम्यक् भविष्यति। धन्यवादः। अन्ये केऽपि वक्तुम् इच्छन्ति वा अथवा अत्र समापयामः? रूपसुधायाः सुभाषयाः भगिनी सम्यक् उक्तं भवत्या। धन्यवादः। अन्ये केऽपि सन्ति वा? 101 to 120 अहं वदामि भगिनी। वदामि वा? आं वदतु। अन्येष्वपि दृश्यते निष्ठा सुयनोर्ध्वनिप् जीर्येतेरतृण
जीर्यते रतृन् छन्दसि लिट् लिटक्कानज्वा क्वसुश्च भाषायां सदवसस्रुवः उपैवान् अनाश्वान् अनुचानश्च लुङ् अद्यतने लङ् अभिज्ञावचने लृट् नयति अनद्यतने लम् अनद्यतयने लङ् अभिज्ञावचने लृट् नयति विभाषा साकाङ्क्षे परोक्षे लिट् अशश्वतोर्लङ् च प्रश्ने च सन्नकाले लट्स्मे हशश्वतोर्लङ् नास्ति हशश्वतोर्लङ् च अशश्वतोर्लङ् च प्रश्ने अशस्वतोर् हरिः अस्तु अशस्वतोर्लङ् च प्रश्ने च सन्नकाले लट्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने तावदेव भगिनी। धन्यवादः। धन्यवादः। अस्तु अत्र समापयामः। मङ्गलं कुर्मः। केनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः।